असुरानजयन्तदप्रतिरधस्याप्रतिरधत्वम् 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 असुरानजयन्तदप्रतिरधस्याप्रतिरधत्वं यदप्रतिरधं द्वितीयो होतान्वाह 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 प्रत्येव तेन यजमानो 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 भ्रातृव्याञ्जयत्यधो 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 अनभिजितमेवाभिजयति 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 दशर्चं भवति दशाक्षर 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 विराड् विराजेमौ लोकौ विधृता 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 वनयोर्लोकयोर्विधृत्या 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 अधो दश अक्षर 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 विराडन्नं विराड् विराज्येवान्नाद्ये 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 प्रतितिष्ठत्य सदि भवा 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 अन्तरिक्षमन्तरि क्षमिवाग्नि ध्रे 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 असुरानजयन्तदप्रतिरधस्याप्रतिरधत्वं यदप्रतिरधं द्वितीयो होतान्वाह। इत्येव तेन यजमानो भ्रातृव्याञ्जयत्यधो अनभिजितमेवाभिजयति दशर्चं भवति दशाक्षर विराड्विराजेमौ लोकौ विधृता वनयोर्लोकयोर्विधृत्या अधो दशाक्षर विराडन्नं विराड्विराज्येवान्नाद्ये प्रतितिष्ठत्यसदि भवा अन्तरिक्षमन्तरिक्षमिवाग्नेध्रमाग्नेध्रे असुरानजयन्तदप्रतिरधस्या प्रतिरधत्वं यदप्रतिरधं द्वितीयो होतान्वाह प्रत्येव तेन यजमानो भ्रातृव्याञ्जयत्यधो अनभिजितमेवाभिजयति दशर्चं भवति दशाक्षर विराड्विराजेमौ लोकौ विधृता वनयोर्लोकयोर्विधृत्या अधो दशाक्षर विराडन्नं विराड्विराज्येवान्नाद्ये प्रतितिष्ठत्यसदि भवा अन्तरिक्षमन्तरिक्षमिवाग्नेध्रमाग्नेध्रे ॐ नमो भगवते रुद्राय आशुशिशानो प्रतिरधं कवचाय हुम्।